दूर्वासासुरवनिताप्तदिव्यमाल्यम् शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्ते स्वदितरदेवतांशजानाम् शापेन प्रतितजरेत निर्झरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरं तदानीं प्रादुष्पन् वरद पुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथेति पर्यशास्वम् सन्धानं कृतवति दानवैसुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमत वासुकिं वरत्रां पातोदौ विनिहित सर्वबीजजाले प्रारब्धे वतनविदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करुसुरारीन् शुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाक्तौ गुरुतरभारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषी प्राणैषी कमटतनुं कठोरपृष्णां वज्रातिस्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्बोधे कुहरगतेन वश्मणात्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथा उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतु दृढमिह सम्मदेन सर्वे आविश्यन्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्धाम भ्रमणजवोन्नमद्गिरीन्द्र न्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ता नुनुगुरुपात पुष्पवर्षाः दैत्योगे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदाते कारुण्यात् तव किल देव वारिवाहः प्रावशन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्दौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्भ्राजन् पवनपुरेश पाहि रोगान् सम्भ्राजन् पवनपुरेश पाहि रोगान्।